विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम नमः ओम हर नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृंगाय उग्राय च भीमाय नमो अग्रे वधाय दूरे वधाय च नमो अन्तरे दिनवृक्षेभ्यो हरिकेतेभ्यो नमस्ताराय नमः शम्भवे मयो भवेद नमः शङ्कराय महेश्वराय च नमः शिवाय च शिवतराय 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 च